सहस्रनामसन्तुष्टां देविकां त्रिशतिप्रियां शतनामस्तुतिप्रीतां ललिताम्बां नमाम्यहम्। चतुर्भुजां चिदाकारं चतुष्षष्टिकलात्मिकां भक्तार्तिनाशिनीं नम्यां ललिताम्बां नमाम्यहम्। कञ्चपत्रायदाक्षीं तां कल्याणगुणशालिनीं कारुण्यसागरां कान्तां ललिताम्बां नमाम्यहम्। आदिरूपमहामायां शुद्धजाम्बूनदप्रभां सर्वेशनायिकां शुद्धां ललिताम्बां नमाम्यहम्। भक्तकाम्यप्रदां भव्यां भण्डासुरवधोद्यतां बन्धत्रयविमुक्तां च ललिताम्बां नमाम्यहम्। भूतिप्रदां भुवन्यस्तां ब्राह्मणादैर्घ्यसंस्कृतां ब्रह्मादिविसर्जिताण्डां ललिताम्बां नमाम्यहम्। रूप्यनिर्मितवक्षोज भूषणामुन्नतस्तनां कृशकट्यन्वितां रम्यां ललिताम्बां नमाम्यहम्। माहेश्वरी मनोगम्यां ज्वालामालाविभूषितां नित्यानन्दां सदानन्दां ललिताम्बां नमाम्यहम्। मञ्जुसम्भाषिणीमेयां स्मितश्यामामितप्रभां मन्त्राक्षरमयीं मायां ललिताम्बां नमाम्यहम्। संसारसागरत्रात्रीं सुराभयविदायिनीं राजराजेश्वरीं नित्यं ललिताम्बां नमाम्यहम्। ललिताम्बां नमाम्यहम्। ललिताम्बां